श्री गुरुभ्यो नमः। श्री गणपतये नमः। सरस्वत्यै नमः। नमो भगवते वासुदेवाय। श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं त्रयोदशं दशकं हिरण्याक्षवधवर्णनम्। हिरण्याक्षन्तावद्वरदभवदन्वेषणपरं चरन्तं सावर्ते पयसि निजजङ्घापरिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुचे नन्दन् धनुजमपि निन्दं स्तव बलम् समायावी विष्णुर्हरति भवदीयाौ वसुमती। प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः। नदन् क्वासौ क्वासाविति स मुनिना दर्शितपथः भवन्तं सम्प्रापद्धरणिधरमुद्यन्त मुदकात्। अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विद्यन्तं दितिसुतमवज्ञाय भगवन्। महीं दृष्ट्वा दंष्ट्राशिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुक्ता मृदविधौ। गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदः नियुद्धे न क्रीडन् घट प्रवोत्कृष्टवियता। रणालोकौत्सुक्यान्मिलति सुरसङ्घे द्रुतममुं निरुन्ध्यासन्ध्यातः प्रथममिति धात्रा जगदिशे। गदोन्मर्दे तस्मिंस्तव खलु गदायान् दितिभुवः गदाघाताद् भूमौ झटिति पतिताया महः भोः। मृदुस्मेरास्यस्त्वन्दनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि दधानो रुरुचिषे। ततः शूलङ्कालप्रतिमऋषिदैत्ये विसृजति विसृजति। ततः शूलङ्कालप्रतिमऋषिदैत्ये विसृजति त्वयि छिन्दन् येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु वितुदंस्त्वां समतनोत् गलन्माये मायास्तव त्वयि किल जगन्मोहनकरीः। भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे विततघनरोषान्धमनसं प्रहृतिभिरभिघ्नन्तमसुरम् स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः। महाकायः सोऽयन्तव चरणपातप्रमथितः गलद्रक्तो वक्त्रादपतदृशिभिः श्लाघितहतिः। तदा त्वामुद्दामप्रमदभरविद्योति हृदयाः मुनीन्द्रासान्द्राभिस्तुतिभिरनुवन्नध्वरतनुम्। त्वचिच्छन्दो रोमस्वपि कुशगणश्चक्षुषि घृतम् चतुर्होतारोङ्घ्रौ सृगपि वदने चोदर इडा ग्रहा जिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यौ वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरस विहारी मधुरिपो
निरुन्ध्यारोगं मे सकलमपि वातालयपते नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते. Only one area, Bhagini. Very correct. Everything. Sixth pada, sixth sloka, second pada. त्वयि छिन्दत्येन करकलितचक्रप्रहरणात्. Chindan, you said it in the beginning. That is only one. Chindat. Correct. Okay, very good. Everything else is correct. धन्यवादः. नमस्ते भगिनी. Namaste. त्रयोदशं दशकं हिरण्याक्षवधवर्णनं हिरण्याक्षं तावद्वरदभवदन्वेषणपरं चरन्तं सावर्ते पयसि निजजङ्घापरिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुचे नन्दन् दनुजमपि निन्दं स्तव बलम् समायावी विष्णुर्हरति भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासाविति समुनिना दर्शितपथः भवन्तं सम्प्रापद्धरणिधर मुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति वसन्तं बहुतरैः दुरुक्तैर्विध्यन्तं दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभ मुदयुक्ता मृधविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदः नियुद्धेन क्रीडन् घटघटरवोद्घुष्टवियता रणालोकौत्सुक्यान्मिलति सुरसङ्ख्ये द्रुतममुं निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मर्दे तस्मिंस्तव खलु गदायां दिति भुवः गदाघाताद्भूमौ झटिति पतितायामहह भोः मृदुस्मेरास्यस्त्वं दनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि दधानोरुचिषे ततः शूलङ्कालप्रतिमऋषि दैत्ये विसृजति त्वयि छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु वितुध्वं समारुष्टो मुष्ट्या स खलु वितुदं स्वां समतनोत् गलन्माये मायास्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे वितत्त घनरोषान्धमनसं गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्नन्तमसुरं स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधीः महाकायः सोऽयं तव चरणपातप्रमथितः गलद्रक्तो वक्त्रादपतदृशिभिः श्लाघितहतिः तदा त्वामुद्दामप्रमदभरविद्रुममारुह्य
द्योतिहृदयाः मुनीन्द्राः सान्द्राभिस्तुतिभिरनुवन्नध्वरतनुम् त्वचिच्छन्दो रोमस्वपि कुशगणश्चक्षुषि घृतम् चतुर्होतारोऽघ्रौ सृगपि वदने चोदरयिडा ग्रहा जिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यौ वरद गलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तव न मुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते. Very good, Bhavini. You two places I just want you to recite once again to hear it properly. 3-1 first pada. Third sloka first pada. अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः Hasantam, I didn't hear it properly. There's different on the shape. The fifth, same first one. गदोर्मध्ये तस्मिंस्तव खलु गदायान्दिति भुवः. In Makara Mari Ketish, first time I heard it Makara, now it's correct. Okay. धन्यवाद भगिनी. धन्यवादः. अथ त्रयोदशं दशकं हिरण्याक्षवधवर्णनम् हिरण्याक्षं तावत् वरद भवदन्वेषणपरं चरन्तं सावत्ते पयसि निजजङ्गा परिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारद मुनिः शनैरुचे नन्दन् धनुजमभि निन्दं स्तव बलम् स मायावी विष्णुर्हरति भवदीयां वसुमती प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासाविति स मुनिना दर्शितपतः भवन्तं सम्प्रापद् धरणिधर मुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विद्यन्तं दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभ मुदयुक्ता वृदविधौ गदा पाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदः नियुद्धेन क्रीडन् घटघटरवोद्गुष्ठवियता रणालोकौत्सुक्यान्मिलति सुरसङ्घे धृतममुम् निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मध्ये तस्मिंस्तव कल गदाया धितिभुवः गदाघाताद् भूमौ झटिति पतिताया महः भोः मृदुस्मेरास्यस्त्वं धनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि दधानो रुरुचिषे
ततः शूलङ्कालप्रतिमरुषि दैत्ये विसृजति त्वयि चिन्दत्येन करकलितचक्रप्रकरणात् समारुष्टो मुष्ट्या स खलु वितुदं स्त्वां समतनोत् गलन्माये माया स्त्वयि किल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे विततघनरोषान्ध मनसम् गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्नन्तमसुरम् स्वपादाङ्कुष्ठेन श्रवणपदमूले निरवधिः महाकायः सोऽयं तव चरणपाथप्रमथितः गलद्रक्तो वक्त्रा दपतदृशिभिः श्लाघितहतिः तदा त्वामुद्दाम प्रमदभर विद्योतिहृदयाः मुनीन्द्राः स्तुतिभिरनुवन्नद्वरतनुम् त्वच्चिच्छन्दो रोमस्वपि कुशगणश्चक्षुषि कृतम् चतुर्होतारोङ्घ्रौ श्रुकपिवदने चोदरयिडा ग्रहाजिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यं वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुकरस विहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते Very good, Bhagini. Very good. One small suggestion. Can you repeat only the 8th sloka, second part, one more time? 8th sloka. गलद्रक्तो वक्त्रादपत दृशिभिः श्लाघितहृतिः Takatiki. हतिः No, that's okay. Like you did it first time, correct? First time when you read it, you Galat Rakto Vaktra, you stopped it there. Tapada Vaktra Tapata Drishibhi, single word. You made a break there. Other than that, everything is correct, Bhagini. धन्यवाद Dhanyavada.